गणेशाय नमः ॐ श्रीमत्परमहंसपरिव्राजकाचार्य समर्थाय नमः ध्यानं ध्यायेच्छान्तं प्रशान्तं कमलसुनयनं योगिराजं दयालुं देवं मुद्रासनस्थं विमलतनुयुतं मन्दहास्यं कृपालुम् सद्यो यो ध्यातमात्रो हरति च सकलां पापजालौघराशिन् भक्तानां हन्निवासो जयति सविदधत् केवलानन्दकन्दं श्रीमत्स्वामी समर्थाथर्वशीर्षं प्रारभ्यते हरि ओं ॐ नमः श्रीस्वामी समर्थाय परमहंसाय दिव्यरूपधारिणे ॐ नमः प्रत्यक्षं दत्तात्रेयात्मने ॐ नमः श्रीपादश्रीवल्लभावतारधारिणे ॐ नमः श्रीमन्नरसिंहसरस्वत्यवतारधारिणे ॐ नमः गाणगापुरादिनानाक्षेत्रनिवासिने ॐ नमः वतारिणे ॐ नमः कर्दलीवनवासिने ॐ वधूताय स्वेच्छाचारिणे ॐ नमः आजानुबाहवे ॐ नमो योनिसंभवे ॐ नमः